तथापि प्रयोगं साधयितुं विसर्जनीयस्य सः इति सूत्रस्य उल्लेखः कृतः। तथैव अद्य अस्माभिः एकं सूत्रं पठिष्यते, कुप्पोः कपौ च। एतदपि विसर्गसन्धिविधायकम् एव सूत्रम् अस्ति। अस्तु, किन्तु प्रसङ्गवशात् प्रयोगं साधयितुं न अत्र तस्य उल्लेखः कृतः वर्तते। पुनः ऋण पे इति अस्माकं सूत्रमस्ति, अद्य अस्माभिः इतः एव चर्चा आरप्स्यते। तर्हि ऋण पे इत्यपि सूत्रं ऋत्वविधायकं सूत्रं भवति। कथम् इति पश्यामः। ऋण इति अत्र यद्यपि नृशब्दः भवति खलु, नृशब्दः न नरौ नरः नरं नरौ ऋण इति द्वितीया बहुवचने ऋण इति रूपं निष्पद्यते तस्य। तर्हि ऋण इति द्वितीया बहुवचनस्य अनुकरणम् अस्ति इत्येवं वदन्ति। इत्युक्ते व्याख्याग्रन्थे एवं लिखितं यत् ऋण इति द्वितीया बहुवचनस्य अनुकरणं, ततः षष्ठी विभक्तिः आयाता। अस्तु, अतः एतत् षष्ठ्यन्तम् अस्ति। किन्तु इदानीम् अस्माभिः जिज्ञास्यते, षष्ठी विभक्तिः आगता चेत् षष्ठी तु न दृश्यते अत्र, अत्र तु द्वितीयान्तमेव पदं दृश्यते अस्माभिः। तर्हि तत्र उच्यते षष्ठेः षष्ठी विभक्तेः सौत्रत्वात् लुक् अस्ति अत्र। इत्युक्ते यद्यपि षष्ठी विभक्तेः लुक् विधायकं शास्त्रं किमपि नास्ति, तथापि सूत्रे षष्ठी विभक्तेः लुक् जातम् अस्ति। अतः अत्र सौत्रत्वात् षष्ठ्ये विभक्तेः लुक् वर्तते इति ज्ञेयम्। अतः ऋण इति षष्ठ्यन्तं पदमस्ति। पुनः एषा जिज्ञासा भवति यत् पुनः प्रातिपदिकम् एतत् जातं खलु, इत्युक्ते प्रातिपदिकावयवस्य नकारस्य लोपः भवति, तर्हि नकारस्य लोपः किमर्थं नहि अत्र। तत्र उच्यते अत्र नलोपाभावः अपि सौत्रत्वात् एव अस्ति। इत्युक्ते यद्यत् कार्यं प्राप्तं किन्तु न जातं, तर्हि तत् सौत्रत्वात् अस्ति अत्र ऋण इत्यत्र। अतः ऋण इति षष्ठ्यन्तम् अत्र अवगन्तव्यम्। पुनः पे इति अस्ति, पे इति पकारे अकारं योजयित्वा, उच्चारणार्थकम् अकारं योजयित्वा पे इति षष्ठ्यन्तं रूपं सप्तम्यन्तं रूपं कृतम् अस्ति। अस्तु, किन्तु अत्र अपेक्षितं किं, पकारे परे, इत्युक्ते पकारः परे अपेक्षितः। अस्तु, प परे भवेत् हलन्तम्। किन्तु अत्र पे इति सप्तम्यन्तं रूपं तदानीमेव भवति यदा अकारान्तं पदम् अस्ति। अतः एतत् दृष्ट्वा एवम् अनुभूयते यत् पूर्णपकार अकारसहितपकारः यदि भवति परे तदानीमेव आदेशः, किन्तु तथा नास्ति। यदि केवलं पकारः अकाररहितोपि पकारः, इत्युक्ते अकाररहितोपि पकारः परे अस्ति चेत् आदेशः भवति। अतः ऋण इति षष्ठ्यन्तम् अस्ति। अतः अस्य कः अर्थः भवति वदन्ति वा? ऋण इत्यस्य सम्पूर्णस्य स्थाने आदेशः प्राप्तः। एवं पदद्वयम् अस्ति अत्र, अन्यानि अपि पदानि सन्ति, चर्चयिष्यामः। ऋण इति षष्ठ्यन्तं पदमस्ति, अतः ऋण इत्यस्य स्थाने इति सामान्येन आयाति। पुनः अलोन्त्यस्य इति परिभाषायाः सहकारेण ऋण इत्यस्य नकारस्य स्थाने आदेशः भवति। अस्तु, अतः ऋण इत्यस्य नकारस्य स्थाने, ऋण इति एवमेव लिखामि, नकारस्य स्थाने। इदानीं पश्यन्तु अत्रापि मतुवसोः रुसम्बुद्धौ छन्दसि इति सूत्रमस्ति खलु, यतः रु इत्यस्य अनुवृत्तिः अस्माभिः दृश्यते सर्वत्र, ततः एव अत्रापि रु इत्यस्य अनुवृत्तिः आयाति। अतः एकं पदम् एतदस्ति, द्वितीयं पदम् एतदस्ति, तृतीयं पदं रुः इति वर्तते। अस्तु, मतुवसोः इति सूत्रात् अस्तु, अतः रुः इति पदमस्ति, एतत् प्रथमान्तं पदं वर्तते खलु। पुनः अत्र उभयथर्क्षु इति एकं सूत्रमस्ति, ततः उभयथा इति पदम् अपि अनुवर्तते।
उभयथा इति पदं सम्बध्यते। उभयथा इत्यस्यापि विकल्पार्थकत्वं एव भवति। अस्तु, उभयथा इत्युक्ते विकल्पेन इत्येव अर्थः अनेन अभिलक्ष्यते। एवं प्रकारेण अस्माकं पार्श्वे यद् यत् पदम् अस्ति इदानीं पश्यामः, नृन् अस्ति, पे अस्ति, पुनः रुः अस्ति, पुनः उभयथा अस्ति। अतः इदानीं नृन् नकारस्य स्थाने, नृन् शब्दस्य नकारस्य स्थाने इत्येवम् अर्थः अस्माकं स्पष्टः खलु, कथम् अयम् अर्थः आगतः। नृन् इत्यस्य स्थाने इत्येवं कृत्वा सम्पूर्णस्य स्थाने आदेशः प्राप्तः, किन्तु अलोन्त्यस्य इति परिभाषा सहकारेण नृन् शब्दस्य नकारस्य स्थाने अन्त्यस्य आदेशः भवति। अतः नृन् शब्दस्य नकारस्य स्थाने पकारे परे रुः भवति, इत्युक्ते रुः आदेशः भवति। स्पष्टं खलु? रु प्रथमान्तम् अस्ति, अतः आदेशः अस्ति। पुनः एतद् उच्यते उभयथा एतत् कार्यं भवति। अस्तु, इत्युक्ते एकस्मिन् पक्षे भवति, एकस्मिन् पक्षे न भवति। अस्तु, एकस्मिन् पक्षे भवति, एकस्मिन् पक्षे न भवति। पुनः किमिति उभयथा अस्ति, क्षन्तव्या, उभयथा अस्ति। उभयथर्क्षु इति एकं सूत्रं वर्तते, ततः उभयथा इति पदम् आयाति, इत्युक्ते उभयथा कार्यं भवति, उभयविधं कार्यं भवति। अस्तु, अनेन विकल्पार्थः अभिलक्ष्यते, किन्तु विकल्पे किं रूपं तत् अस्माभिः द्रक्ष्यते। इत्युक्ते एकस्मिन् पक्षे रु आदेशः भवति, एकस्मिन् पक्षे रु आदेशः न भवति। अतः एवं पश्यन्तु, यथा नृन् शब्दः अस्ति, अत्र परिस्थितिः एवम् आयाति। पुनः पकारः यदि परे अस्ति चेत् अस्य एकस्मिन् पक्षे रु आदेशः भवति, एकस्मिन् पक्षे रु आदेशः न भवति। अस्तु, सम्यक् खलु? अयमेव अर्थः उभयथा इत्यनेन अभिलक्ष्यते। एतत् स्पष्टं खलु? क्रियते वा उभयथा? किमिति? विकल्पं क्रियते। आम्, उभयथा इत्युक्ते उभयविधम्, इत्युक्ते रू भवति किन्तु उभयविधम् अपि रूपं दृश्यते, इत्युक्ते रू घटितम् अपि भवति, अपरत्र च रू इति आदेशः न भवति अपि। अस्तु, उभयथा इत्यनेन विकल्पबोधः भवति अत्र। सम्यक् खलु? किन्तु अत्र पश्यामः, अत्र सूत्रार्थकरणे लघुसिद्धान्तकौमुद्यां नृन् पे इति सूत्रस्य अर्थकरणे नृन् इत्यस्य रुर्वा, अत्रापि वा इति पदं दृश्यते खलु, तत् वा इति पदम् अनेनैव आगतं, यथा अन्यतरस्याम् आयाति चेदपि वयं वदामः खलु वा इति विकल्पेन भवति, तथैव उभयथा इति पदम् आगतं चेत् विकल्पेन एतत् कार्यं कारयति। अस्तु, एतदर्थम् एव अत्र नृन् पे इत्यत्र रुर्वा इति लिखितं, रुः वा, पुनः पे इत्युक्ते पकारे परे। सम्यक् खलु? स्पष्टम् अस्ति, अस्य अर्थः स्पष्टः खलु? एतत् स्मरामः इदानीम्, एतस्य प्रयोगः भविष्यति, एतत् स्मरामः इदानीम्। अस्तु, अग्रिमं सूत्रं स्वीकुर्मः। एतत् नृन् इत्यस्य पकारे परे रु आदेशः विकल्पेन भवति इति केवलं स्मरणीयम् इदानीं। केन सूत्रेण भवति एतत्? नृन् पे इति सूत्रेण भवति। पुनः अग्रिमं सूत्रम् अस्ति कुप्पोः कप्पौ च, अस्य चर्चा प्रायः जाता आसीत् ह्यः, ह्यः अस्य प्राप्तिः आसीत्, किन्तु एनं प्रबाध्य अस्माभिः सम्पुङ्कानां स्ववक्तव्यः इत्यस्य उपयोगः कृतः आसीत्। अत्र पश्यन्तु, द्वितीयं सूत्रम् अस्ति अस्माकं कुप्पोः कप्पौ च, कुप्पोः कप्पौ च, एतत् अर्धविसर्गः ककारात् पूर्वम् अस्ति चेत् का संज्ञा भवति, वयं पठितवन्तः खलु। आम्, कप्पौ च। अस्तु, अत्र पदत्रयं दृश्यते, पदत्रयं दृश्यते अत्र, कुप्पोः इति एकं पदं, पुनः अर्धविसर्गः
ककारः अर्धविसर्गः पकारः इत्युक्ते जिह्वा मूलीय उपधमानीय। आम् आम् तदेव अहं तस्य द्वारं पिदधन्ति कृपया। अत्र पश्यन्तु पदत्रयमस्ति कुप्पोः पुनः कप्पौ च। अस्तु, कुप्पोः इत्यपि समस्तं पदम् अस्ति, ककारश्च पकारश्च इत्युक्ते कूच पूज इत्येवम् अस्ति, कुश्च कुश्च पुनः कुश्च इत्येवम् अस्ति, कुह इति भवति, कुह च पुनः कुश्च इत्युक्ते कु अस्ति पुनः पु अस्ति, पूच पूच पुश्च पुश्च इति कुपु इति भवति, कुपु दीर्घरूपं भवति इति कुपु। तयोः कुप्पोः अस्तु एवं रूपम् अस्ति, एतत् सप्तम्यन्तं रूपं भवति कुप्पोः इति, तयोः इति सप्तमी द्विवचनान्तं रूपम् अस्ति। यद्यपि षष्ठी द्विवचने अपि एतदेव रूपं, तथापि अत्र सप्तमी द्विवचनान्तं पदम् अस्ति, यतोहि अस्माभिः तादृशः एव अर्थः अपेक्षितः वर्तते। पुनः अक अपौ च, अत्रापि द्वितीयं पश्यामः, अह कश्च पुनः अपश्च इत्येवम् अत्रापि सन्धिविच्छेदः भवति इति अक अपौ। एतस्य अक इत्यपि उच्चारणं क्रियते, क क इत्यपि उच्चारणं, कप्पौ कप्पौ इत्युक्ते ककारद्वयसदृशम् अस्य उच्चारणमपि बहुत्र क्रियते, पुनः अक अपौ इत्यपि उच्चारणं क्रियते। अस्तु, तर्हि अत्र कूच पूच इति, कू इत्यनेन किम् अस्माभिः ज्ञायते, कू इति कस्य बोधकः भवति, कवर्गस्य बोधकः, पुनः अत्र पू इति द्विवचनान्ते दीर्घः अस्ति, एवं किम् अस्ति, अत्र कू अस्ति पुनः पू अस्ति, पुनः पू इत्यनेन कस्य बोधः भवति, पवर्गस्य, अतः सामान्येन कवर्गे पवर्गे च परे इत्येवम् अर्थः आयाति खलु, यतोहि सप्तम्यन्तं पदमस्ति, अतः कवर्गे पवर्गे च परे। पुनः पश्यन्तु अक अपौ इति इत्युक्ते प्रथमा विभक्तेः द्विवचनार्थं रूपम् अस्ति, अतः अयं कस्य बोधं कारयति, कस्य बोधकः अस्ति, आदेशस्य, सम्यक् अस्ति, आदेशस्य, अतः अक अपौ आदेशौ स्तः। पुनश्च चकारः अस्ति, चकारः इति अव्ययपदम्। पुनः पश्यामः इदानीम् अस्मिन् पदे भवेत् किन्तु कस्य स्थाने भवेत् इति अत्र अस्माभिः न ज्ञायते, अतः सूत्रान्तरेण अत्र पदम् अपेक्षितमस्ति। पुनः अत्र विसर्जनीयस्य सः इति सूत्रेण विसर्जनीयस्य इति पदम् आयाति, विसर्जनीयस्य। अस्तु, एतत् षष्ठ्यन्तं पदमस्ति, अतः विसर्जनीयस्य अस्य स्थाने आदेशः भविष्यति। विसर्जनीयस्य इत्युक्ते विसर्गस्य, एवं विधाया आकृतेः विसर्गः उच्यते, अस्य स्थाने, विसर्गस्य स्थाने इत्येवं या आकृतिः, अस्य स्थाने आदेशः भवति, कः आदेशः भवति, जिह्वामूलीयः पुनः उपध्वानीयः, अक अपौ आदेशौ भवतः, कदा, कु पु यदा परे भवति, कवर्ग पवर्गश्च यदा परे भवति। अस्तु, तर्हि अस्य परिस्थितिं पश्यामः, विसर्गः भवति पुनः कु अस्ति पुनः पु अस्ति चेत् अक अपौ आदेशौ भवतः इत्येवम् उक्तमस्ति। अस्तु, तर्हि अत्र पश्यामः, अत्र निमित्तम् अपि द्वयम् अस्ति, पुनः आदेशौ अपि द्वौ स्तः, अतः द्वयोः यथासङ्ख्यं क्रियते, इत्युक्ते यदा कवर्गः परे अस्ति चेत् विसर्गस्य अक आदेशः, पुनः यदा पवर्गः परे अस्ति चेत् विसर्गस्य अयम् आदेशः, अप आदेशः। अस्तु,
किन्तु अत्र एकः अवधेय विषयः अस्ति विसर्गस्य स्थाने सम्पूर्णः अयम् आदेशः न भवति विसर्गस्य स्थाने अयम् अर्धविसर्ग एव आदेशः किन्तु अत्र पुनः पश्यामः चेत् अहका इति किमर्थं लिखितं चेत् उच्चारणार्थम् एव लिखितम् अस्तु एवं सामान्येन अर्धविसर्गस्य उच्चारणं न शक्यते खलु अर्धविसर्गस्य वयम् इच्छामः चेत् उच्चारणं न शक्यते अतः तस्य उच्चारणं कारयितुं कथञ्चित् तस्य प्रदर्शनं कर्तुं सूत्रे तथा लिखितम् अस्ति किन्तु वस्तुतः किं भवति विसर्गस्य स्थाने अर्धविसर्ग एव आदेशः भवति नो चेत् इदानीं प्रयोगं द्रक्ष्यामः एतस्य अर्थः स्पष्टः इदानीं वर्गे पवर्गे च परे इदानीम् अन्येपि विषयाः सन्ति सावधानतया शृण्वन्ति अत्र बहवः विषयाः सन्ति अत्र कवर्गे पवर्गे च परे विसर्गस्य स्थाने अक अपौ आदेशो भवतः इति सामान्येन अस्य अर्थः इदानीं पश्यामः चकारः अस्ति अत्र अत्र चकारः इति पदमपि अस्ति खलु अतः अत्र वदन्ति चात् विसर्गः इत्युक्ते चकारेण विसर्गस्य विसर्गः एव तिष्ठति कश्चनपि आदेशः न भवति इत्युक्ते यदा विसर्गानन्तरं कवर्गः अस्ति अथवा पवर्गः अस्ति तदा एकस्मिन् पक्षे अस्य अर्धविसर्गत्वं भविष्यति किन्तु अपरस्मिन् पक्षे अस्य विसर्गत्वम् एव तिष्ठति यतोहि सूत्रे च इति पदम् अस्ति चकारेण विसर्गः एव गृह्यते चात् विसर्गः इति अत्र पङ्क्तिः अपि लिखिता चात् विसर्गः तस्य अयं भावः शर्परि विसर्जनीयः इति एकं सूत्रम् अस्ति ततः विसर्जनीय इत्यस्य अत्र अपकर्षणं भवति तर्हि चकारेण विसर्गस्य विसर्ग एव आदेशः अस्तु स्पष्टं खलु स्पष्टमस्ति किमिति वदन्तु वा इत्यर्थः नै चात् अत्र विसर्गः गृह्यते चकारेण अत्र विसर्गपदस्य सम्बन्धः भवति विसर्जनीयः इत्येवं लिख्यते खलु विसर्गस्य कृते विसर्जनीयः अपकर्षणं भवति शर्परे विसर्जनीयः इति सूत्रेण अत्र चकारबलेन अत्र विसर्जनीयपदस्य सम्बन्धः भवति अस्तु अतः कुप्पोः परे इत्युक्ते कवर्गे पवर्गे च परे विसर्गस्य इदानीं सामान्येन यद् आयाति तत् पश्यामः हु अस्ति पुनः विसर्गानन्तरं हु अस्ति चेत् आं वदन्तु इति ग्रहणं करणीयं यतोहि कु इति कवर्गस्य बोधकः भवति अस्माभिः तत्र अनुदितसवर्णस्य चाप्रत्ययः इत्यत्र पठितं खलु उदित च सवर्णस्य ग्राहकः भवति अत्र कु इत्यस्य वस्तुतः स्वरूपम् एवं भवति इति अस्माभिः प्रायः चर्चितम् अस्ति अतः अत्र उ इत्यस्य इत् संज्ञा अस्ति अतः अयम् उदित् इत्युच्यते तर्हि उदित् सवर्णस्य ग्राहकः भवति इदानीं ककारस्य सवर्णाः पश्यामः चेत् अपूह विसर्जनीयानां कण्ठः इत्यनेन कवर्गस्य सम्पूर्णस्य कण्ठस्थानं पुनः प्रयत्नं यदि पश्यामः अभ्यन्तरप्रयत्नः यदि अस्माभिः दृश्यते तर्हि कादयो मानसानाः स्पर्शाः इत्युक्ते मकारपर्यन्तं स्पर्श अस्ति अतः स्पृष्टं प्रयत्नं स्पर्शानां तर्हि ककारादारभ्य नकारपर्यन्तं स्पृष्टमेव प्रयत्नं भवति अतः उच्चारणस्थानं प्रयत्नं च मेलयित्वा सवर्णसंज्ञा क ख ग घ ङ इत्येतेषां भवति अतः पु इत्यनेन वर्गस्य ग्रहणं कवर्गस्य ग्रहणं तथैव पु इत्यनेन पवर्गस्य ग्रहणम् अस्तु किन्तु अत्र एकः इतोपि विषयः अस्ति मया वक्तव्यः इदानीं वक्ष्यते इदानीं पश्यन्तु विसर्गस्य स्थाने एवम् उक्तम् अस्ति अहक अहपौ स्तः इत्येवम् आदेशः भवति यदि एवम् अस्ति चेत्
किन्तु एकस्मिन् पक्षे विसर्गस्य विसर्ग एव तिष्ठति। एतत् कथं लभ्यते? चकार बलेन लभ्यते। सूत्रे यदि चकार ग्रहणं न स्यात् तर्हि सर्वदैव यदा विसर्गानन्तरं ककारः अस्ति चेत् तस्य जिह्वामूलीयः एव अभविष्यत्, पुनः पवर्गः अस्ति चेत् उपधमानीयः एव अभविष्यत्। अस्तु, एतावत् स्पष्टम् अस्ति। इदानीम् एकः अंशः यः वक्तव्यः, पश्यन्तु, विसर्गस्य आदेशः विसर्जनीयस्य सः इति उत्सर्गसूत्रम् अस्ति सामान्यतया। अस्तु, तेन किम् उच्यते? इदानीं कस्य कस्य स्थाने प्राप्तम्? अत्र क, ख, ग, घ, न, एतत् सर्वमपि भवति चेत् अयम् आदेशः इति सूत्रं दृष्ट्वा अस्माभिः ज्ञायते। किन्तु इदानीम् अत्र एकः विचारः वर्तते, अत्र प, फ, ब, भ, घ। अस्तु, अत्र पश्यन्तु, एतानि यदि यानि सूत्राणि सन्ति, इत्युक्ते यथा वा शरी अस्ति, पुनः पुप्पोः कपौ च अस्ति, सम्पुङ्कानां सो वक्तव्यः अस्ति, एतत् सर्वम् अपि विसर्जनीयस्य सः इत्यस्य क्षेत्रे सङ्कोचाय एव आयाति। अस्तु, तर्हि विसर्जनीयस्य सः इति किं वदति? विसर्गस्य सकारादेशः भवति खरि परे। अस्तु, खर् परे अपेक्षितं भवति। खर् खर् प्रत्याहारे के के वर्णाः आयान्ति? सम्यक् खलु, एतानि अक्षराणि आयान्ति खलु। अतः प्रथम द्वितीय एव वर्गीय व्यञ्जने परे विसर्गस्य आदेशः प्राप्तः। अतः अत्रापि एतद्वयमेव स्वीक्रियते, न तु गकारः घकारः घकारादिकम्। अस्तु, ककारे खकारे च परे, पुनः पकारे पकारे च परे, यतोहि एतत् यदि परे अस्ति चेत् विसर्गस्य आदेशः एव न प्राप्तः। सामान्येन सूत्रेण एतत् लक्ष्यते, किन्तु यदा एतस्य वास्तविकं पश्यामः, उत्सर्गं दृष्ट्वा पुनः अपवादस्य अर्थज्ञानं कुर्मः, तर्हि ककारे खकारे च परे विसर्गस्य अक आदेशः, तत्रापि अर्धविसर्ग एव आदेशः, ककारः अत्र उच्चारणार्थम्। अस्तु, एतत् इदानीम् उदाहरणं पश्यामः चेत् स्पष्टं भविष्यति। पुनः तथैव पकारे फकारे परे एव विसर्गस्य स्थाने आदेशः प्राप्तः, अतः अनेनापि पकारे फकारे परे एव विसर्गस्य अर्धविसर्गः क्रियते, पुनः एकस्मिन् पक्षे विसर्गः क्रियते। आं वदन्तु, इदानीं काचित् जिज्ञासा अस्ति। हा न आगतं खलु, यतोहि शर् पुनः हल् अस्ति, तत्र हकारः अस्ति। अस्तु अस्तु, इदानीम् उदाहरणं पश्यामः। एतत् अपि स्मर्यते, ऋण्पे इत्यनेन इदानीम् उक्तं यत् ऋण् इत्यस्य पकारे परे रू आदेशः विकल्पेन भवति, नकार तदपि ऋण् इत्यस्य नकारस्य स्थाने भवति। पुनः अनेन उच्यते, यदि विसर्गानन्तरं कवर्गः अस्ति, पुनः पवर्गः अस्ति चेत् विसर्गस्य अर्धविसर्गादेशः। एतद्वयमपि स्मरणीयम्, इदानीम् अस्माकम् उदाहरणम् आयाति। अस्तु, अहम् एतत् मार्जयामि, भवन्तः स्मरन्तु। अत्र एतत् लिखितमस्ति, यद्यपि पश्यामः। इदानीम् उदाहरणम् अस्ति नृन् पाहि। किम् उदाहरणम् अस्ति? नृन् पुनः पाहि पाहि, एतदस्ति खलु। अत्र नृन् शब्दः अस्ति, पुनः पाहि इत्यत्र आदौ कः वर्णः वदन्तु? आदौ पकारः अस्ति, सम्यक्। तर्हि नृन् इत्येतदनन्तरं पकारः अस्ति, तर्हि नकारस्य स्थाने कः आदेशः भविष्यति? रु आदेशः भविष्यति। स अपि रु आदेशः विकल्पेन भविष्यति, इत्युक्ते एकस्मिन् पक्षे रु आदेशः भविष्यति, एकस्मिन् पक्षे न भविष्यति। यस्मिन् पक्षे रु आदेशः अस्ति चेत् नृ अस्ति, पुनः रु इत्यत्र उकारस्य इति संज्ञा रकारः अवशिष्यते, नृ पुनः र पुनः पाहि अस्ति खलु, पाहि।
पुनः अत्र पश्यामः अत्र यदा रू आदेशः नास्ति यतो नृन् पाहि इत्यनेन विकल्पेन क्रियते अतः यस्मिन् पक्षे रू आदेशः नास्ति चेत् नृन् पुनः पाहि सम्यक् खलु अस्तु इदानीं एतत् अस्माभिः परः यः सूत्रं पठितम् आसीत् यः अपि तस्य उपयोगः आसीत् अस्माकं पाठे अत्र सूत्रम् आयाति अत्रानुनासिकः पूर्वस्य तु वा आयाति खलु यतोहि रूप्रकरणम् अस्ति अतः अत्रानुनासिकः पूर्वस्य तु वा इत्यनेन अस्य अनुनासिकत्वं विधास्यते ऋकारस्य अस्तु तदपि विकल्पेन क्रियते अत्रानुनासिकः पूर्वस्य तु वा अतः अनुनासिकत्वं यदा भवति नृञ् इत्येवं भवति पुनः रकारः अस्ति पुनः पाहि अस्ति यदा अनुनासिकत्वं नास्ति चेत् किं सूत्रम् आयाति यदा एतद् नास्ति अत्रानुनासिकः नास्ति चेत् अनुनासिकात् परो अनुस्वारः तर्हि अनेन अनुस्वारादेशः क्रियते नृञ् पुनः र पुनः पाहि अत्र इदानीं किं सूत्रम् आयाति वदन्ति वा सर्वसानयोर्विसर्जनीया तर्हि विसर्गादेशः क्रियते नृञ् पुनः पाहि तथैव अत्रापि नृञ् पुनः पाहि इदानीम् अस्य विषयः आयाति कपोः कपौ च अस्तु यतोहि विसर्गानन्तरम् इदानीं पश्यन्तु अस्माभिः पकारः दृश्यते अस्तु सामान्येन अत्रापि विसर्जनीयस्य सह इत्यनेन सकारस्य प्राप्तिः किन्तु तस्य अपवादभूतं शास्त्रं कुप्पोः कपौ च इत्यनेन अत्र अह्पौ आदेशः क्रियते खलु अह्प आदेशः क्रियते सम्यक् खलु यतोहि अस्माभिः दृष्टं पकारः अस्ति चेत् अह्प आदेशः इदानीं पश्यामः अत्र मया उक्तम् आसीत् यद्यपि एतत् उक्तं किन्तु आदेशः कः भवति अयमेव आदेशः भवति अस्तु यतोहि यदि एवम् अत्र विसर्गस्य स्थाने पश्यन्तु यदि एवम् अस्ति चेत् पकारद्वयं भवेत् रूपे किन्तु पकारद्वयम् अस्माभिः न दृश्यते एतेनैव ज्ञायते यत् विसर्गस्य स्थाने तु अर्धविसर्ग एव आदेशः किन्तु ततः परं पकारः स्वतः एव लभ्यते अस्तु पुनः अर्धविसर्गादेशे कृते सति एकस्मिन् पक्षे अत्रापि अर्धविसर्गादेशः भवति एकस्मिन् पक्षे च अर्धविसर्गादेशः न भवति पुनः एकस्मिन् पक्षे तु एतदेव रूपं सम्यक् खलु यदा अयम् आदेशः न भवति यतोहि चात् विसर्जनीयः इति उक्तः अतः यदा अनेन विसर्गस्य विसर्ग एव तिष्ठति तदा एतदेव रूपं यदा अर्धविसर्गः क्रियते च तदा एवं रूपं दृश्यते नृञ् पुनः पाहि सम्यक् खलु एतद् द्वितीयम् उदाहरणं पुनः अत्रापि तथैव पश्यामः विसर्गस्य अर्धविसर्गः विकल्पेन भवति इत्युक्ते एकस्मिन् पक्षे विसर्गः एव तर्हि अत्र रूपद्वयं भवति अत्र लिखामि नृञ् अस्ति पुनः पाहि एतदस्ति पुनः नृञ् अस्ति पुनः पाहि अस्तु इत्येवं प्रकारेण रूपचतुष्टयम् अस्य भवति पुनः अत्र पश्यन्तु यदा नृञ् पाहि इति अस्ति तदा रूप्रकरणं नास्ति खलु इत्युक्ते रु आदेशः न जातः सम्यक् खलु अतः रूप्रकरणं नास्ति तर्हि अत्रानुनासिकः पूर्वस्य तु वा इत्यस्यापि विषयः न भवति पुनः अनुनासिकात् परो अनुस्वारः इत्यस्यापि विषयः न भवति तदा नृञ् पाहि इति योजयित्वा रूपं भवति नृञ् पाहि योजयामः अत्रैव नृञ् पाहि एवम् अर्धनकारः अपि लेखितुं शक्यः नृञ् पाहि सम्यक् खलु इत्येवं प्रकारेण पञ्चरूपाणि अस्माकं पुरस्तात् आयाति एतत् एव अत्र दत्तमस्ति ग्रन्थे यदि पश्यामः कुप्पोः कपौ च इति सूत्रं लिखितं
पुनः लिखन्ति कवर्गे पवर्गे च परे विसर्गस्य अक पौस्तः पुनः चाद विसर्गः। एतत् स्पष्टं खलु? अयम् अर्थः स्पष्टः खलु? अस्तु, चाद विसर्गः। तर्हि विसर्गः भवति चेत् एकस्मिन् पक्षे विसर्गस्य विसर्ग एव तिष्ठति, तर्हि एतदपि रूपं प्रयोगयोग्यं भवति। पुनः अत्र उदाहरणपञ्चकं दत्तम् अस्ति। एकस्मिन् पक्षे यदि पश्यामः चेत् अनुनासिक घटितं पुनः अर्धविसर्ग घटितं रूपम् अस्ति, पुनः पाहि अस्ति। तत्रैव एतत् पूर्वं प्रथमम् उदाहरणम् एतद् अस्ति, पुनः द्वितीयम् उदाहरणं दत्तं विसर्ग घटितं, नहीं प्रथमम् एतद् उदाहरणं दत्तम् अस्ति, द्वितीयम् एतद् अस्ति, पुनः तृतीयम् उदाहरणं पश्यामः चेत् अनुस्वार घटितं पुनः अर्धविसर्ग घटितम्। अतः तृतीयम् एतद् उदाहरणम् अस्ति अस्माकं, चतुर्थम् एतत्, पुनः पञ्चमे एतत् लिखितं, यत्र किमपि अन्यत् कार्यं न भवति, किमपि कार्यं न जातं, ऋण् अस्ति पुनः पाहि अस्ति, यतोहि ऋण् शब्दस्य रु आदेशः अपि विकल्पेन भवति। अतः एकस्मिन् पक्षे सामान्येन ऋण् पाहि इति प्रयोक्तुं शक्यः। एतानि एते अपि प्रयोगाः अस्माभिः कर्तुं शक्याः। अस्तु, स्पष्टं खलु? वदन्तु, इत्युक्ते जनान् रक्ष, इत्युक्ते यथा हरिः अस्ति खलु, वयं वदामः हे हरि नृन् पाहि, जनान् पाहि, रक्ष इत्युक्ते जनानां रक्षां कुरु। अस्तु, अग्रे चलामः इदानीम्। अस्माकम् अग्रिमं सूत्रं यद् अस्ति तत् सन्धिविधायकं नास्ति, अपि तु संज्ञासूत्रम् अस्ति। किं सूत्रम् अस्ति? तस्य परमामरेडितम्। आम्, सूत्रम् अस्ति तस्य परमामरेडितम्, तस्य परमामरेडितम्। अनेन आमरेडितसंज्ञा क्रियते। का संज्ञा क्रियते? आम्रेडित संज्ञा क्रियते, यतो हि तस्य उपयोगः भविष्यति अग्रे, अतः संज्ञासूत्रमिदं दत्तम् अस्ति। आम्रेडित इयं संज्ञा अस्ति अत्र। अस्तु, आम्रेडितम् इति उक्तं खलु, आम्रेडितम् इति संज्ञा अस्ति, प्रथमान्तं पदम् अस्ति, संज्ञाबोधकम्। पुनः अन्यत् अन्यः यः अंशः अस्ति सूत्रे, तस्य पुनः परम् इति पदम्, तस्य पुनः परम्। एतत् पदद्वयं सङ्गी इत्युक्ते सङ्गी अंशः भवति। इदानीं तस्य इति षष्ठ्यन्तं पदम् अस्ति, अनेन एतत् सूत्रं किम् अस्ति, सर्वस्य द्वे इति सूत्रं पठितं, ततः परम् अस्ति तस्य परमामरेडितम् इति, अतः द्विरुक्तस्य अधिकारे आयाति, इत्युक्ते सर्वस्य द्वे इत्यनेन द्विर्वचनत्वविधानं क्रियते। एतत् अधिकारसूत्रं भवति, अनेन द्विर्वचनं सर्वत्र सम्बध्यते, इत्युक्ते यः यः अंशः अग्रे उक्तः तत्र द्विर्वचनत्वं भवति इत्येवम् अष्टाध्याय्यां सूत्रमिदं वर्तते। ततः परम् अस्ति तस्य परमामरेडितम्, अतः द्विरुक्तप्रकरणे एतत् सूत्रं पठितम् इति कृत्वा तस्य इत्यनेन द्विरुक्तस्य इत्यर्थः आयाति। अर्थ इत्युक्ते तस्य इति सर्वनामपदं यत्र कुत्रापि वयं पश्यामः तत्र सर्वनामपदं बुद्धिस्थपरामर्शकं भवति। यदा वयं द्विरुक्तप्रकरणम् अध्येतुम् आरब्धवन्तः तदा अस्माकं बुद्धौ द्विरुक्तं भवति, द्विरुक्तप्रकरणं भवति, अतः तस्य इति पदेन तस्यैव बोधः भवति, द्विरुक्तस्य इत्यर्थः नाम भवति। अतः तस्य इत्यस्य कः अर्थः? द्विरुक्तस्य। कथं? यतोहि सर्वस्य द्वे इति सूत्रम् अस्ति, सर्वस्य द्वे इत्यस्यैव परिधौ तस्य, आं वदन्तु, तदेव वदामि खलु, पश्यन्तु, सर्वस्य द्वे इति सूत्रमस्ति, अस्य सूत्रस्य संख्या भवति सर्वस्य द्वे इति सूत्रम् इतः पूर्वमेव पठितम्, अस्य सूत्रस्य पश्यन्तु, 8-1-2 वर्तते खलु, अष्टमाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रं, प्रथमं सूत्रम् एतद् भवति। अस्तु,
सर्वस्य द्वे इति अधिकार सूत्रम अपि अस्ति अस्य अधिकारः चलति पुनः अस्तु तर्हि सर्वस्य द्वे इत्यस्य अधिकारः अस्ति चेत् तस्य इदानीं सर्वस्य द्वे इदानीं उच्चरितवन्तः वयम् इत्युक्ते सर्वस्य द्विर्वचनत्वं भवति इति अस्य अर्थः तदा अस्माकं बुद्धौ इदानीं किम् अस्ति द्विर्वचनत्वम् इदानीं सर्वनाम पदम् आयाति तदा वदति तस्य परम आम्रेडितम् इत्युक्ते इदानीं सर्वनाम पदं सर्वत्र यदा यथा वयं वदामः रामः गच्छति अस्तु पुनः वदामः सः गच्छन् पठति तर्हि सः इत्यनेन कस्य बोधः इदानीं रामस्य तथैव यदा वयं वदामः सर्वस्य द्वे अस्तु पुनः वदामः तस्य तर्हि इदानीं किम् अस्माकं तस्य पदेन बुध्यते द्विरुक्तस्य सर्वस्य नहि सर्वस्य इति तु अस्ति एव सर्वस्य इति तु अस्ति एव सर्वस्य द्वे भवतः इदानीं द्वे भवतः इत्युक्तं खलु द्वे भवतः इति प्रधानम् अस्ति यथा पश्यन्तु रामः गच्छति इति उक्तवन्तः तर्हि कः गच्छति इति प्रधानम् अस्ति खलु तथैव सर्वस्य द्वे भवतः अत्र द्वे भवतः इति प्रधानम् अस्ति खलु अस्माकं बुद्धौ किम् आगतं सर्वस्य इति स्थितम् अथवा द्विरुक्तिः स्थिता यथा अहं वदामि सबका द्विरुच्चारण होता है तदा भवत्या बुद्धौ किं स्थितं द्विरुच्चारणं भवति इति अर्थः आगतः खलु सर्वस्य इति क्वचित् गौणं भवति वयं जानीमः सर्वस्य द्विरुच्चारणं भवति किन्तु द्विरुच्चारणं भवति इति मुख्यार्थः स्थितः इदानीम् अस्य पुनः तस्य इति पदम् आगच्छति चेत् अस्यैव परामर्शः अनेन क्रियते द्विरुक्तस्य इत्युक्ते यस्य द्विरुच्चारणं तस्य इदानीं बोधः भवति खलु वयं प्राक्टिकलि पश्यामः चेत् एतदेव भवति खलु अर्चना जी स्पष्टमस्ति अतः तस्य इति पदेन द्विरुक्तस्य इत्यर्थः लभ्यते पुनः द्विरुक्तस्य परम् परम अस्ति इत्युक्ते परावयव बोधकम् अस्ति एतत् अस्तु एतत् परम इति पदम् अवयववाची अस्ति अतः द्विरुक्तस्य परावयवः परम इत्युक्ते परावयवः अस्तु परावयव इत्यपि वक्तुं शक्यः अथवा उत्तरांशः इत्यपि वक्तुं शक्यः तस्यापि अयमेव अर्थः अतः द्विरुक्तस्य परावयवः आम्रेडित संज्ञकं भवति इति अस्य अर्थः आगच्छति अस्तु तस्य परमाम्रेडितम् इत्यनेन यथा पश्यन्तु वृक्षं वृक्षम् अस्ति वृक्षं वृक्षं वदामः चेत् द्विरुक्तम् अस्ति खलु द्विरुक्तम् अस्ति एतदपि अतः अस्य द्विरुक्तस्य द्विरुक्तं किं सम्पूर्णं द्विरुक्तम् अस्ति द्विवारम् उच्चारणं वृक्षशब्दस्य जातम् अतः द्विरुक्तम् एतदस्ति पुनः द्विरुक्तस्य परम् इत्युक्ते परावयवः मया उक्तः अतः उत्तरावयवः अस्य यः भवति तस्य आम्रेडितसंज्ञा भवति अस्तु एवं प्रकारेण आम्रेडितसंज्ञा भवति अस्य यथा वयं वदामः तथैव पश्यन्तु एकम् अन्यमपि उदाहरणं बहुत्र द्वित्वं भवति नित्यवीप्सयोः एकं सूत्रम् अस्ति उत्सर्गसूत्रं सामान्येन येन पौनःपुन्ये अर्थे अथवा वीप्सा द्योत्ये इत्युक्ते यदा साकल्येन अस्माभिः सम्बन्धः इष्यते तदानीं द्विरुक्तिः भवति तत् विधानम् अस्ति नित्यवीप्सयोः द्वे भवतः इत्येवम् अस्य सम्बन्धः सर्वस्य द्वे इत्यस्य तत्रापि गच्छति तथैव अस्ति कान् कान् कः कौके अस्ति खलु कः कौके कं कौ कान् इति द्वितीया बहुवचने कान् प्रयोगः अस्ति अतः कान् कान् प्रष्टुम् इच्छति भवान् इत्येवं यदा वदामः तर्हि द्विरुक्तिः अस्ति खलु आम् कान् कान् वक्तुम् इच्छामः कान् कान् प्रष्टुम् इच्छामः अहं कान् कान् जनान् प्रश्नान् प्रष्टुम् इच्छामि तर्हि कान् कान् इति द्विरुक्तिः अस्ति खलु अतः अत्रापि द्विरुक्तस्य परम् परम् किम् अस्ति इदानीं परावयवः कः एषः अस्ति वा द्वितीयः कान् इति अस्तु अतः अस्य का संज्ञा भविष्यति आम्रेडितसंज्ञा भवति अस्तु एतत् एव उच्यते तस्य परम् आम्रेडितम् इति सूत्रेण अस्तु आम्रेडितसंज्ञा विधायकम् इदानीम् अस्य प्रयोगः आयास्यति अस्तु
अस्माभिः अग्रिमं सूत्रं दृश्यते तत्र अस्माभिः एतस्य प्रयोगः द्रक्ष्यते अस्तु एतत् स्पष्टं खलु अस्तु किमिति आम्रेडित इत्युक्ते संज्ञा अस्ति यथा गुणः संज्ञा अस्ति खलु वृद्धिः संज्ञा अस्ति तस्य अर्थविचारः अस्माभिः न क्रियते इत्युक्ते तथैव गृह्यते परम् आम्रेडित संज्ञं भवति यतोहि आम्रेडित शब्देन कार्याणि उक्तानि सन्ति शास्त्रे अतः आम्रेडित कः भवति कस्य एषा संज्ञा भवति इति ज्ञापयितुं केवलं तस्य परमाम्रेडितम् इति उक्तं वर्तते परावयवः एव आम्रेडित संज्ञकः एतद् एव आम्रेडितं क्वचित् कान् इति आम्रेडितं क्वचित् वृक्षम् इति आम्रेडितं क्वचित् अन्यत् किमपि पदं यत्र द्विरुक्तम् अन्यत् अस्ति चेत् द्विरुक्तस्य आम्रेडित संज्ञा किमपि वा भवितुम् अर्हति किन्तु दुरुक्तस्य परावयवः भवेत् तस्य आम्रेडित संज्ञा भवति अस्तु आम् नाम भवति आम् नाम अस्ति परावयवस्य दुरुक्तस्य यः परावयवः तस्य नाम अस्ति आम्रेडित इति अस्तु नहीं नामना अर्थः प्रष्टव्यः किन्तु अत्र एतस्य व्युत्पत्तिलभ्यः अर्थः अस्माभिः न दृष्टः अस्तु व्युत्पत्तिलभ्यार्थं विचारयामः विचारयिष्यामः तदपि अहमिदानीं न विचारितवती श्वः वदिष्यामि अहम् आम्रेडित शब्दस्य शाब्दिकः अर्थः कः किन्तु अत्र शाब्दिकः न स्वीकरणीयः इति मम अभिप्रायः अस्तु यथा पश्यन्तु यथा इत्युक्ते कस्यापि नाम चक्रपाणिः अस्ति पश्यन्तु एकम् उदाहरणं यच्छामि व्यवहारे यत् प्रचलितम् अस्ति चक्रपाणिः प्रयोगः कस्य कृते श्रीकृष्णस्य कृते किन्तु इदानीं कस्यापि नाम अस्ति चक्रपाणिः तदा तस्य चक्रे पाणिः अस्ति पाणौ चक्रः चक्रम् अस्ति वा नास्ति खलु केवलं नाम अस्ति तस्य अतः संज्ञासु संज्ञी यत् अस्ति तत्र संज्ञार्थः न सङ्घटते अस्तु तस्य व्युत्पत्तिलभ्यार्थः न सङ्घटते अस्तु अतः किम् अस्ति तस्य नित्यसमासः भवति संज्ञासु इति उच्यते अतः तत्र अलौकिकविग्रहः तु क्रियते किन्तु लौकिकविग्रहवाक्यं न भवति संज्ञासु अस्तु एतत् विधानम् अस्ति यत्र कुत्रापि यदि समस्तं पदं दृश्यते यथा चक्रपाणिः अस्ति व्रजभूषणः अस्ति चेत् तस्य यदि वयं व्युत्पत्तिलभ्यार्थं स्वीकुर्मः चेत् संज्ञी यः अस्ति मांसपिण्डः तत्र न सङ्घटते एव अपि तु तत्तु अतिरिक्तं किमपि अर्थं वदति यः अर्थः अस्माकं पुरस्तात् संज्ञीरूपेण न तिष्ठति अस्तु अतः संज्ञायाः अर्थविचारः बहुत्र न क्रियते किन्तु एतस्य अर्थः विचारयितुं शक्यः शब्दः अस्ति चेत् अर्थः व्युत्पत्तिलभ्यार्थोऽपि अस्ति किन्तु अत्र व्युत्पत्तिलभ्यार्थेन प्रयोजनं नास्ति इति मे अभिप्रायः अस्तु आं वदन्तु हिमांशुजी किञ्चित् उच्चैः वदन्ति परावयवः यः भवति तस्य आम्रेडित कस्यापि दुरुच्चारणं नहि शास्त्रविहितम् इत्युक्ते सर्व इत्युक्ते दुरुच्चारणस्य यत्र विधानम् अस्ति यदा वयं वदामः वृक्षं वृक्षं प्रति सिञ्चति तर्हि एकैकं वृक्षं सिञ्चति अत्र बीप्सार्थः अस्ति अस्तु तथैव कान् कान् पृच्छति अत्रापि बीप्सार्थम् बीप्सार्थः गम्यते तथैव पुनः पुनः पठति अस्तु इति अस्मिन् अर्थे यदि विधानम् अस्ति यत्र पुनः पुनः अर्थे दुरुक्तस्य विधानम् अस्ति तत्र यदि दुरुक्तिः अस्ति तर्हि परावयवः दुरुक्तस्य इत्युक्ते सर्वस्य द्वैतस्य अधिकारे पठितः खलु सामान्येन बालकः इति वदामः चेत् तत्र दुरुक्तिः नास्ति इत्युक्ते वारद्वयं प्रयोगः कृतः एकस्यैव शब्दस्य किन्तु दुरुक्ते दुरुक्तौ यस्य इत्युक्ते यादृशं विधानम् अस्ति शास्त्रे दुरुक्तिः कुत्र कुत्र भवेत् इति विहितं वर्तते तत्रैव परावयवस्य आम्रेडितसंज्ञा अस्तु आम् किम् इत्युक्ते कुत्र न भवति यथा उदाहरणं यच्छन्ति वा सीता सीता
तदेव अहम् उक्तवती खलु सर्वस्य द्वैतस्य अधिकारे यानि यानि सूत्राणि सन्ति दुरुच्चारण विधायकानि तेन यदि तत्र विधानम् अस्ति चेत् अवश्यं भविष्यति, किन्तु विधानं नास्ति चेत् स्वेच्छया यदि वयं कमपि शब्दं वारद्वयम् उच्चारयामः तस्य प्रयोजनं नास्ति। इत्युक्ते तत्र अर्थः दुरुच्चारणस्य अस्माभिः अतिरिक्तः अर्थः न अपेक्षितः। सीता शब्दस्य यः अर्थः स एव अर्थः यदि स्वीकरणीयः तर्हि का आवश्यकता दुरुच्चारणस्य? पुनः अनावश्यकस्य दुरुच्चारणस्य कृते एतत् विधानं नास्ति, अपि तु शास्त्रे यत्र यत्र दुरुच्चारणत्वम् उक्तं सर्वस्य द्वे इत्यस्य अधिकारे तत्रैव परावयवस्य आम्रेडितसंज्ञा भवति। अस्तु अस्तु हिमांशुजी, आम् अग्रे चलामः। इदानीम् अस्माकं सूत्रमस्ति कानाम्रेडिते, कानाम्रेडिते एतद् अपि ऋत्वविधायकं सूत्रं भवति। इत्युक्ते अनेन उच्यते, अत्र पश्यन्तु कान् अस्ति, कान् इत्यपि यथा नृन् इत्यत्र द्वितीया बहुवचनान्तं रूपं तत्र षष्ठी विभक्तेः अलुक् अस्माभिः परिकल्पितम् आसीत्, तथैव कानाम्रेडिते इत्यत्रापि कान् इति पदं यदस्ति वस्तुतः एतत् द्वितीया विभक्तेः बहुवचनम् अस्ति, किन्तु अत्र षष्ठ्या अलुक् जाता अस्ति इति व्याख्याकारेषु व्याख्याकारैः उक्तं वर्तते। अतः व्याख्यानेन अस्माभिः ज्ञायते यत् कान् इति पदं षष्ठ्यन्तम् अस्ति, किन्तु अत्र षष्ठीविभक्तेः सौत्रत्वात् लुक् जातम् अस्ति। अस्तु, अतः कान् इति षष्ठ्यन्तं पदम् अस्ति। पुनः आम्रीडिते अस्ति, आम्रीडिते इत्यस्य कः अर्थः भवति? सप्तम्यन्तं रूपमिदं आम् आम्रीडिते परे। इदानीम् आम्रेडितं किम् इति अस्माभिः ज्ञातं, पुनः आम्रेडिते परे अनेन कार्यं क्रियते, परे इत्यर्थः लभ्यते, अतः कान् इत्यस्य कार्यं क्रियते। पुनः मतुवसोः रुसम्बुद्धौ छन्दसि इत्यनेन अत्रापि रु इत्यस्य सम्बन्धः भवति। अस्तु, तर्हि कान् इत्यस्य आम्रेडिते परे रु इति आदेशः भवति, कान् इति सम्पूर्णस्य स्थाने आदेशः प्राप्तः, अत्रापि अनूत्यस्य इति परिभाषा आयाति, पुनः कान् इत्यस्य नकारस्य स्थाने आदेशः भवति। अतः अत्र कान् अस्ति, पुनः आम्रेडितसंज्ञकं यदि अस्ति अत्र सामान्येन आम्रेडितसंज्ञकं यदि अस्ति तर्हि कान् इत्यस्य नकारस्य रु आदेशः भवति इति उच्यते सूत्रेण अनेन। अस्तु, अर्थे कश्चन क्लेशः अस्ति वा? सूत्रार्थे कश्चन क्लेशः? तर्हि अग्रे चलामः। पश्यन्तु इदानीं नित्यवीप्सयोः इति सूत्रेण यदा वीप्सा अर्थे कान् इत्यस्य द्वित्वं भवति, इत्युक्ते अहं सर्वान् अपि वक्तुम् इच्छामि, कान् कान् प्रष्टुम् इच्छति इत्युक्ते सम्पूर्णांशः कः इत्युक्ते के ते यान् भवति प्रष्टुम् इच्छति, भवान् वा प्रष्टुम् इच्छति इत्येवं यदि वाक्यम् अस्ति चेत् प्रत्येकम् अवयवः अत्र उल्लिखितः खलु। इत्युक्ते यथा बालकं बालकं प्रतिपृच्छति, प्रति इत्यस्य योगे दुरुच्चारणस्य विधानम् अस्ति, अतः वृक्षं वृक्षं प्रतिसिञ्चति इत्युक्ते वृक्षं वृक्षम् इत्यस्य तत्र विरुक्तिः भवति प्रति इत्यस्य योगे। अतः एवं प्रकारेण वीप्सार्थे अत्रापि कान् कान् इत्यस्य द्वित्वं भवति। एतस्य यद्यपि यथा प्रकरणम् आयास्यति नित्यवीप्सयो इति सूत्रं वयं पठिष्यामः तथा तदानीम् अस्य स्पष्टप्रतिपत्तिः यद्यपि भविष्यति तथापि सामान्येन अत्र ज्ञेयः, अत्र कान् शब्दस्य यदा नित्यवीप्सयोः इति सूत्रेण द्वित्वं भवति कान् कान् इति भवति। पुनः अग्रे किञ्चन वाक्यप्रयोगः अस्ति कश्चन, कान् कान् भवति चेत् परम् अत्र परस्य आम्रेडितसंज्ञा अस्ति खलु, आम्रेडितमस्ति एतत्, अतः इदानीं सूत्रं किं वदति? आम्रेडिते परे कान् इत्यस्य नकारस्य रु भवति, अतः इदानीम् अस्य रु आदेशः भविष्यति। अस्तु,
एतत् अयं रु आदेशः केन सूत्रेण कृतः? कानाम रेडिते इति सूत्रेण, यतो हि तत् एदम् एवं वजति यत् आम रेडिते परे, आम रेडित संज्ञके परे कान इत्यस्य नकारस्य रु आदेशः भवति, अतः रु आदेशः अस्ति। पुनः का पुनः रु इत्यत्र दकारः अवशिष्टः, पुनः कान इति, पुनः अत्रापि रु प्रकरणम् अस्ति, एतदपि अस्ति खलु। अतः पूर्वसूत्रं किम् आयास्यति अत्रापि वदन्तु? अत्रानुनासिका पूर्वस्य तुवा, तर्हि एकस्मिन् पक्षे अनुनासिकत्वं विधीयते, तर्हि कान र पुनः कान। अस्तु, यस्मिन् पक्षे अत्रानुनासिकः न भवति चेत् किं भवति? किं सूत्रम् आयाति? अनुनासिकात् परो अनुस्वारः, अतः तेन अनुस्वारागमः क्रियते चेत् कान इति। अस्तु, पुनः अत्र किं सूत्रम् आयाति? खरवसानयोर्विसर्जनीयः, तर्हि अत्र रकारस्य विसर्गादेशः क्रियते। अस्तु, इदानीं पश्यन्तु, अत्र कुप्पोः कप्पौ च इत्यस्य इत्युक्ते विषयः अस्ति खलु, विसर्गानन्तरं तकारः अस्ति अत्र, किन्तु तस्यापि बाधकम् एकं वचनं कृतम् अस्ति, सं पुङ्कानां सो वक्तव्यः। अत्र केवलं सं पुं पुनः कान् इति त्रयमेव पठितं, पुनः आनुपूर्वी निर्देशः अस्ति अत्र। पुनः यदि पश्यामः कुप्पोः कप्पौ च, तत्र सामान्येन कवर्गे पवर्गे कवर्गे पवर्गे परे इति उक्तं वर्तते, किन्तु अत्र सम्पुङ्कानां सो वक्तव्यः इति वार्तिके कान् इत्यस्य स्पष्टनिर्देशः अस्ति, अतः यदि कान् इत्यस्य ककारः परे अस्ति चेत् विसर्गस्य अक आदेशः न भवति कुप्पोः कप्पौ च इत्यनेन, यतोहि यदि कान् इत्यत्रापि कुप्पोः इत्यस्य प्रवृत्तिः भविष्यति चेत् सम्पुङ्कानाम् इत्यस्य क्वचित् अपि स्थलमेव न अवशिष्यते, अतः यत्र कुत्रापि कान अस्ति चेत् विसर्गस्य सकारादेशः एव भवति। केन वार्तिकेन सम्पुङ्कानां सो वक्तव्यः, तेन उच्यते खलु कान सम्बन्धि यदि विसर्गः अस्ति चेत् तस्य सकारः भविष्यति। अस्तु, पुनः एतत् कान अतिरिक्तं यत्र यत्र ककारः अस्ति तत्र सर्वत्र इत्युक्ते कुप्पोः कप्पौ च इत्यस्य कृते अवकाशः अस्ति एव, अतः अत्र सम्पुङ्कानां सो वक्तव्य इत्यनेन सकारादेशः, तर्हि सकारादेशः भवति चेत् अस्य कांस कान इति रूपं, पुनः अत्रापि सकारादेशः भवति चेत् कांस कान इति रूपम्। अस्तु, एवं प्रकारेण रूपद्वयं निष्पद्यते, कांस कान पृच्छति एवं प्रयोगः क्रियते, कान कान पृच्छति इति प्रयोगः अस्ति, तर्हि यदि सन्धिकार्यम् अत्र कुर्मः, वाक्ये यतोहि विवक्षाधीनं सन्धिकार्यम्, अतः कान कान पृच्छति इत्यपि वक्तुं शक्यः, कांस कान पृच्छति इति यदि सन्धिकार्यं कर्तुम् इच्छामः चेत् प्रयोगद्वयम् अस्माभिः तत्र कर्तुं शक्यते। सम्यक् खलु? इदानीम् अग्रिमं सूत्रमस्ति छेच इति, एतत् कुर्मः यतोहि अद्य विलम्बेन कक्षा आरब्धा, एतत् प्रकरणमपि पुनः अस्माकं समाप्स्यते। अग्रिमं सूत्रं किं? छेच, उच्चारयन्ति वा एकवारं, किं सूत्रमस्ति? छेच अस्ति, छे अस्ति पुनः च अस्ति, अत्रापि पदद्वयं दृश्यते, पदद्वयं दृश्यते अत्रापि, पश्यन्तु छे इति एकं पदम् अस्ति, छे इति एकं पदम् अस्ति, सप्तम्यन्तं वर्तते, पुनश्च इति अव्ययपदं वर्तते इति वयं जानीमः। अत्रापि अत्र पश्यन्तु, अत्र संहितायाम् इत्यस्य अधिकारः भवति, एकः नूतनः अधिकारः आगतः संहितायाम्, संहितायाम् इत्यस्य अधिकारः अत्रापि भवति, सन्धिकार्ये सर्वत्रापि भवति प्रायः, अतः अत्रापि संहितायां विषये इति उल्लिखितम् अस्ति चेत् संहितायाम् इत्यस्य अधिकारलब्धः अयं
एतत् पदम् अस्ति इति ज्ञेयम्। अत्र पश्यामः एतत् सूत्रं यद् भवति षष्ठमाध्यायस्य प्रथमपादस्य एकसप्ततितमं सूत्रं भवति। अस्याधिकारः षष्ठमाध्यायस्य प्रथमपादस्य षट् पञ्चाशत् अधिक एकशतं सूत्रं यावत् भवति। अस्तु, अतः मध्ये एव छेच इति सूत्रम् आपतति। एतत् यत्र सन्धिविधायकानि सूत्राणि प्रायः अत्रैव अन्तर्भवन्ति, इत्युक्ते यानि यानि सूत्राणि सन्ति तानि संहितायां कार्यं कुर्वन्ति। अतः छेच इति सूत्रम् अस्य संख्यां पश्यामः चेत् संहितायाम् इत्यस्य क्षणमेकम् संहितायाम् इत्यस्य एतस्य संख्या भिन्ना अस्ति, वदामि अहम् इदानीमेव वदामि। अस्तु, तर्हि एतस्य अधिकारः आयाति। पुनः एकं सूत्रम् अस्ति ह्रस्वस्य पिति कृते तुक्। अस्तु, किं सूत्रम् अस्ति वदन्तु एकवारं। ह्रस्वस्य पिति कृते तुक्। आम्, ह्रस्वस्य आम् ह्रस्वस्य पितिकृति तुक् इति सूत्रमस्ति। ततः तुक् इत्यस्य सम्बन्धः भवति पुनः ह्रस्वस्य इत्यस्यापि सम्बन्धः भवति। अतः पदद्वयं सम्बध्यते, ह्रस्वस्य पुनः तुक् इति च, एतत् पदद्वयं सम्बध्यते। पश्यन्तु एतस्य किम् अस्ति, एतत् एका लघुसिद्धान्तकौमुदी अस्ति, तत्र संख्याभेदः अस्ति बहुत्र। एतस्य एषा संख्या, एतस्य एषा एव संख्या या मया लिखिता अस्ति। अस्तु, स्पष्टम् इदानीम् अष्टाध्याय्यां पश्यामः चेत् एतस्य एषा एव संख्या, पुनः एतत् अत्रैव संहितायाम् इत्येतदनन्तरं साक्षात् पठितं छेच इति, अत्रापि अस्य अधिकारः अस्ति। अस्तु, पुनः एकं सूत्रमस्ति ह्रस्वस्य इति कृते तुक्। ततः ह्रस्वस्य इति पदं पुनः तुक् इति पदम् आयाति। अस्तु, तुक् इत्यत्र एवं भवति, ह्रस्वस्य इति षष्ठ्यन्तं पदमस्ति, पुनः तुक् इति वर्तते। तुक् इति प्रथमान्तं पदमस्ति, अतः आदेशबोधकम् एतत् पदं भवति। अस्तु, इदानीम् अस्य अर्थं पश्यामः चेत् छे परे, छे इति सप्तम्यन्तम् अस्ति, अतः छे परे इत्युक्ते छकारे परे संहितायां विषये ह्रस्वस्य तुगागमः भवति। इत्युक्ते अत्र ह्रस्वः अस्ति कश्चन अपि वर्णः, अचः एव ह्रस्वभेदः भवति खलु। अतः ह्रस्वः अस्ति पुनः छकारः परे अस्ति चेत् ह्रस्वस्य तुगागमः भवति। इदानीं तुक् इति किदागमः भवति, अतः पूर्वं भवतु परं वा, परं भवति केन शास्त्रेण, आद्यन्तं पठितौ। अतः अत्र ह्रस्वः कश्चन भवेत् तर्हि अत्र तुगागमः भवति। अस्तु, अस्य उदाहरणं पश्यामः। शिव अस्ति पुनः छाया अस्ति, शिवशब्दः अस्ति पुनः छाया यदि अस्ति, अत्र पश्यन्तु ह्रस्व अकारः अस्ति अत्र, पुनः अत्र छकारः अस्ति, अतः ह्रस्वस्य इदानीं तुगागमः भवति चेत् एतद् अनन्तरम् अत्र तुगागमः खलु, तुक् भवति। तुक् इत्यत्र ककारस्य इति संज्ञा पुनः उकारस्य इति संज्ञा लोपः, अत्र किम् अवशिष्यते, तुक् इत्यत्र तकारः अवशिष्यते, अतः साक्षात् एवं लेखितुं शक्यः खलु अस्माभिः, शिव त छाया, तकारः अस्ति पुनः छाया अस्ति। अत्र पश्यन्तु अत्र किं भवति, सर्वप्रथमं जलां जशु अन्ते इत्यनेन जष्टुं विधीयते। अस्तु, तर्हि तकारस्य दकारः भवति, पुनः जष्टुं विधीयते, पुनः स्तोष्टुनाश्चु इत्यनेन दकारानन्तरं छकारः अस्ति चेत् दकारस्य, वदन्तु कः आदेशः भवति इदानीं स्तोष्टुनाश्चु इत्यनेन दकारस्य, जकारादेशः जकारः भविष्यति खलु, यतोहि छकारः अस्ति अनन्तरं श्चु अस्ति चवर्गस्य अस्ति, अतः चवर्गः एव आदेशः। अस्तु, तर्हि दकारस्य जकारः। इदानीं खरिच इत्यनेन चर्त्वे कृते सति चकारः, पुनः शिव अस्ति
पुनः च अस्ति पुनः छाया अस्ति मेलयामश्चेत् शिवच्छाया अत्र पश्यन्तु अत्र किम् अस्ति पूर्वम् अत्र अस्माभिः एषा जिज्ञासा अत्र सामान्येन भवति अत्र तकारः छकारः अत्रापि अस्ति सामान्येन अत्र चर्त्वं किमर्थं न विहितं भवति खलु अत्रैव चकारं कुर्मः चेत् शिवच्छाया इति रूपं भवति किन्तु अत्र अस्माभिः पूर्वं जष्ट्वं कृतं पुनः स्तोश्चुनाश्चु इति योजितं पुनः चर्त्वं खरिच इत्यनेन चर्त्वं कृतं पुनः रूपसिद्धिः एवम् एतदर्थं भवति यतोहि एतेषां सूत्राणां यदि पूर्वत्वं परत्वं यदि वयं विचारयामः तर्हि झलांजशु अन्ते इत्यस्य दृष्टौ स्तोश्चुनाश्चु इति असिद्धं भवति परशास्त्रम् अस्ति पुनः अत्र यदा अत्रापि पश्यन्तु दकारः अस्ति पुनः छकारः अस्ति चेत् अत्रापि खरि च स्तोश्चुनाश्चु द्वयोः प्रसक्तिः किन्तु तत्र खरि च इत्यस्य स्तोश्चुनाश्चु इति सूत्रदृष्ट्या असिद्धत्वम् अतः स्तोश्चुनाश्चु इत्यस्य प्रवृत्त्या दकारः पुनः यदा जकारादेशः कृतः चेत् खरिच इत्यनेन जकारादेशः कृतः अतः शिवच्छाया इति रूपम् अस्तु एवं प्रकारेण छेच इत्यस्य अर्थः अस्माभिः संहितायां विषये इत्युक्ते संहितायाः यदा विषयः भवति तदानीम् एव इत्युक्ते संहितायाः विषयः कुत्र कुत्र भवति इति वयं दृष्टवन्तः आस्म खलु संहितैकपदे नित्यानित्या धातु उपसर्गयोः इत्येवं प्रकारेण संहितायाः विषयाः अस्माभिः दृष्टाः आसन् इतः परम् अस्माकं प्रकरणस्य अन्तिमं सूत्रम् अस्ति तदपि कुर्मः पुनः श्वः आरभ्य वदन्तु छे च इत्यत्र छे परे दुगागमः छे पश्यन्तु एकवारम् अस्य अर्थं पश्यामः अत्र चकारः इत्युक्ते ह्रस्वस्य पिति कृते तुक् अस्ति खलु तस्य सङ्ख्यां पश्यामः तदनन्तरम् एव एतत् सूत्रं पठितम् अस्ति इत्युक्ते संहितायाम् इत्येतदनन्तरम् अस्ति ह्रस्वस्य पिति कृते तुक् इत्यस्य लाभार्थम् एव तत्र चकारग्रहणं तस्य सङ्ख्यां पश्यामः एकवारं ह्रस्वस्य पिति कृते तुक् इत्यस्य सङ्ख्या द्रष्टव्या दृष्ट्वा एकवारं सूचयन्तु अस्य पश्यन्तु एतत् ह्रस्वस्य पिति कृति तुक् इत्यस्य सङ्ख्या एषा अस्ति अस्तु अतः चकारेण अत्र ह्रस्वस्य पुनः तुक् इति पदलाभाय एव चकारग्रहणम् अस्ति अस्तु किम् अस्ति अत्र निमित्तनिर्देशः अस्ति एव छे इति निमित्तं तु अत्र निर्दिष्टम् एव पुनः अस्माभिः किम् इष्यते स्थाने नास्ति अत्र आदेशः नास्ति अतः ह्रस्वस्य पिति कृति तुक् अत्र पिति कृति यत् अस्ति तत् निमित्तबोधकं पदम् अस्ति अतः तस्य सम्बन्धः अत्र न भवति पुनः ह्रस्वस्य पुनः तुक् इति पदद्वयोः अत्र सम्बन्धः भवति चकारबलेन सम्यक् खलु नै अनेन विकल्पेन कार्यं न क्रियते अनेन नित्यमेव कार्यं क्रियते ह्रस्वानन्तरं छे परे किमिति किं लिखितमस्ति किं लिखितमस्ति वदन्तु अत्र मम पुस्तके तु तुक् वा न लिखितं वा अस्ति चेत् विकल्पेन न भवति एतत् वा कुत्र कस्मिन् पुस्तके लिखितम् एतत् मम मत् पार्श्वे पुस्तकद्वयम् अस्ति लघुसिद्धान्तकौमुद्या उभयत्र वा इति पदस्य उल्लेखः नास्ति पुनः रूपद्वयमपि न दत्तम् अस्ति अस्तु आं प्रेषयन्तु अहमपि द्रक्ष्यामि एतस्य वैकल्पिकत्वं भवति न वा टीकासु अहं द्रक्ष्यामि रूपं न प्रदत्तमस्ति खलु अतः आं वा इति पदस्य किम् अस्ति पदान्ताद् वा इति अस्ति खलु पदान्ताद् वा इति वयं पठिष्यामः तर्हि दीर्घात् छे परे तुग् वा भवति इति उक्तं वर्तते अतः पदान्ते दीर्घात् छे परे तुग् वा भवति अत्र प्रायः वा इति पदं यदस्ति तस्य तत्र सम्बन्धः जातः अस्ति एवं वैकल्पिकत्वं नास्ति अस्ति अस्तु पुनः आं वदन्तु हिमांशुजी
किमित्युक्ते पश्यन्तु हिमांशु जी, एतत् किम् अस्ति, मया उक्तम् अस्ति खलु, एषः एकम् उपरि अधः वा भवितुम् अर्हति, यतो हि सम्पादनभेदेन। मत्पार्श्वे भवतः पार्श्वे का अष्टाध्यायी अस्ति वदन्तु। तदस्ति खलु, मत्पार्श्वे पुष्पादीक्षितमातुः अष्टाध्यायी वर्तते, संस्कृतभारत्या एव प्रकाशितम् एतत् नवदिल्लीप्रान्तेन। पुनः एतत् पुस्तकम् अस्ति मत्पार्श्वे, अत्र एषा एव संख्या दत्ता अस्ति। अस्तु, किम् अस्ति, बहुषु अष्टाध्यायीषु संख्याभेदः अस्माभिः अवलोक्यते सम्पादनभेदेन, क्वचित् एकं सूत्रं त्यक्तं चेत् सम्पूर्णस्य संख्याभेदः जायते। अस्तु, किन्तु प्रामाणिकं किम् एतस्य, यदि सङ्कलय्य सम्पादनं केनचित् क्रियते चेत् वक्तुं शक्यते अस्माभिः। अस्तु हिमांशुजी, सम्यक् अस्ति। अस्तु, तर्हि अग्रे चलामः वा। एकम् एव सूत्रम् अस्ति अस्मिन् प्रकरणे अवशिष्टम्, श्वः पुनः प्रकरणान्तरस्य अथवा किमपि अस्माभिः अतिरिक्तं कर्तुं शक्यः। पुनः एतत् पश्यामः चेत् स्पष्टं भविष्यति, कुर्मः पुनः त्यजामः। पदान्ताद् वा अस्ति, पदान्ताद् वा अस्ति, अत्र दीर्घात् इति एकं सूत्रम् अस्ति, तत् अनुवर्तते। दीर्घात्, दीर्घात् इति सूत्रमेव अस्ति, दीर्घात् इति सूत्रात् एतत् सूत्रम् अत्र अनुवर्तते। पुनः पदान्तात् अस्ति, पदान्तात् अस्ति, पुनः वा अस्ति। पुनः अत्रापि ह्रस्वस्य पितिकृति तुक् इत्यनेन केवलं तुक् इति सम्बध्यते। किमर्थं ह्रस्वस्य सम्बन्धः न, यतोहि दीर्घात् इति पदम् अत्र लिखितं, ह्रस्वविरोधि पदम्, अतः ह्रस्वस्य सम्बन्धः न भवति, केवलं तुक् इत्यस्य सम्बन्धः भवति, अतः तुक् भवति। पुनः छे च इत्यतः छे इति पदमपि आयाति, अतः पदान्तात् दीर्घात् छे परे तुगागमः विकल्पेन भवति। इत्युक्ते अत्र पदम् अस्ति यत्र अन्ते दीर्घः वर्तते, पुनः अत्र यदि छकारः अस्ति चेत् अस्य तुगागमः, दीर्घस्य तुगागमः विकल्पेन भवति। अस्तु, अत्र यद्यपि पदान्तात् दीर्घात् पुनः छे, यद्यपि प्रथमदृष्ट्या अस्माकम् एषः अंशः दृक्पथं न आयाति, तथापि एतत् विचारयोग्यः अस्ति यत् अत्र पञ्चम्यन्तम् अपि अस्ति, सप्तम्यन्तम् अपि अस्ति, अतः उभयनिर्देशे पञ्चमी निर्देशो बलियान् इति सूत्रम् अत्र इति परिभाषायाः अत्र प्रसक्तिः भवेत्, पुनः छकारस्य स्थाने तुगागमः भवेत्। अस्ति खलु एवम्? अस्तु, ऊर्जकं यच्छन्तु कृपया। अत्र छे परे, किन्तु अस्माभिः कः अर्थः इष्यते, छे परे एव तुगागमः क्रियते चेत् अस्माकं प्रयोगसिद्धिः भवति। कथम् इत्युक्ते, दीर्घस्य एव तुगागमः किमर्थम्, अस्याः परिभाषायाः अत्र प्रवृत्तिः किमर्थं न, अत्र एकं ज्ञापकं वर्तते। इत्युक्ते यत्र कुत्रापि अस्माकं सन्देहः भवति तत्र व्याख्यानेन तु निश्चयः क्रियते एव, पुनश्च यदि आचार्याणां व्यवहारः अस्ति यथा ह्रस्व दीर्घान् इत्युक्ते व्यञ्जनानाम् अच् शु इत्युक्ते अच् प्रत्याहारे ग्रहणं न भवति इत्यत्र अनुनासिक इति निर्देशस्य ज्ञापकत्वं, तथैव अत्रापि दीर्घस्यैव तुगागमः भवति इत्यत्र एकं सूत्रं ज्ञापकम् अस्ति, एकं सूत्रम् अस्ति विभाषा, विभाषा सेना, तत्र अग्रे अस्ति सुराच्छाया, छाया शाला निशाना, शाला एवं कृत्वा सूत्रम् अस्ति एतत्। अस्मिन् सूत्रे यदि वयं पश्यामः चेत् सुराच्छाया इति प्रयोगः दत्तः वर्तते। अस्तु, अत्रापि चकारः इति तुगागमस्यैव वर्तते, किन्तु अत्र वयं पश्यामः तुगागमः अस्ति इत्युक्ते कित् अस्ति चेत् अन्तावयवः एव भवति, यदि छकारस्य तुगागमः स्यात् तर्हि चकारः एतदनन्तरं प्रयोक्तव्यः आसीत्, किन्तु अत्र आकारानन्तरं चकारः दृश्यते इत्युक्ते आकारानन्तरं तुग् दृश्यते, अतः एतेनैव प्रयोगेन ज्ञाप्यते
यत् दीर्घात् परे एव तुगागमः भवति। अत्र च उभय निर्देशे पञ्चमी निर्देशो बलियान इति सूत्र इति परिभाषायाः प्रवृत्तिः च न भवति। अस्तु, स्पष्टं खलु? अतः दीर्घस्यैव तुगागमः भवति। इदानीम् उदाहरणं पश्यामः। लक्ष्मी अस्ति, पुनः छाया अस्ति। अत्र दीर्घः वर्तते वा? ईकारः दीर्घः अस्ति खलु, अतः दीर्घः अस्ति। अस्य दीर्घः पुनः छकारः अपि परे अस्ति, अतः दीर्घस्य विकल्पेन तुगागमः भवति। वा इति पदम् अस्ति खलु, अतः एकस्मिन् पक्षे तुगागमः भवति, एकस्मिन् पक्षे न भवति। यदा तुगागमः न भवति तदा सामान्येन लक्ष्मी छाया इत्यपि प्रयोगः। एतत् स्पष्टं खलु? यदा तुगागमः न भवति चेत् वर्णसम्मेलनं लक्ष्मी छाया इति रूपमपि भवति, पुनः लक्ष्मी छाया। यदा तुगागमः भवति चेत् लक्ष्मी पुनः अत्र तकारः भवति। पूर्ववद् एव अस्य पूर्वं झलां जशु अन्ते इत्यनेन जष्टं विधीयते, दकारः पुनः श्रुत्वं क्रियते जकारः, पुनः चर्त्वेन जकारस्य चकारादेशे कृते सति लक्ष्मी छाया इति रूपं भवति। सम्यक् खलु? एवं प्रकारेण रूपद्वयं निष्पद्यते पदान्तात् वा, इत्युक्ते अत्र यः दीर्घः भवेत् स पदान्तोऽपि भवेत्। पदस्यैव अन्त्यावयवः दीर्घः भवति चेदेव तुगागमः विकल्पेन भवति। पुनश्च तत्र निमित्तं किं? छे परे, छकारे परे। अत्र कण्डिशन् द्वयं वर्तते, पदान्तदीर्घः भवतु पुनः छकारपरे अपि भवतु, तदानीं तस्य तुगागमः विकल्पेन भवति। अस्तु, तर्हि पदान्ताद् वा इत्यस्य अर्थं पश्यामः चेत् दीर्घात् पदान्तात् छे तुग् वा, इत्युक्ते दीर्घात् पदान्तात् छे परे तुगागमः विकल्पेन भवति। किन्तु कस्य भवति इति जिज्ञासायां दीर्घस्यैव भवति, यतोहि सुरात् छाया इति निर्देशः अस्ति अस्माकं पार्श्वे। अस्तु, स्पष्टं खलु? आं, वदन्तु। दीर्घात् इति सूत्रम् अस्ति एकं, तस्य सम्बन्धः भवति अत्र। अस्तु, तस्यैव सम्बन्धः भवति। सम्यक् खलु? अस्तु, तर्हि अत्रैव विरमामः। इदानीम् अस्माकं हलसन्धिप्रकरणं सम्पूर्णं, तर्हि जिज्ञासाः सन्ति चेत् पृच्छन्तु, कक्षा अत्रैव विरम्यते।